अथ 47 सर्गः। सेनापतीन् 500 प्रमापितान् हनूमता सानुचरान् सवाहनान् निशम्य राजा समरोद्धतोन्मुखम् कुमारमक्षम् प्रसमैक्षताक्षम् स तस्य दृष्ट्यर्पणसम्प्रचोदितः प्रतापवान् काञ्चन चित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो द्विजातिमुख्यैर्हविषेव पावकः ततो महान् बालदिवाकरप्रभम् प्रतप्तजाम्बूनदजालसन्ततम् रथम् समास्थाय ययौ स वीर्यवान् महाहरिम् तम् प्रति नैरृतर्षभः ततस्तपः सङ्ग्रह सञ्चयार्जितम् प्रतप्तजाम्बूनदजालचित्रितम् पताकिनम् रत्नविभूषितध्वजम् मनोजवाष्टाश्ववरैः सुयोजितम् सुरासुराधृश्यमसङ्गचारिणम् तडित्प्रभम् व्योमचरम् समाहितम् सतूणमष्टासि निबद्धबन्धुरम् यथाक्रमावेशितशक्तितोमरम् विराजमानम् प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभम् रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः सपूरयन् खञ्च महीम् च साचलाम् तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सह तोरणस्थितम् समर्थमासीनमुपागमत्कपिम् सतम् समासाद्य हरिम् हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितम् विस्मितजातसम्भ्रमम् समैक्षताक्षो बहुमानचक्षुषा स तस्य वेगम् च कपेर्महात्मनः पराक्रमम् चारिषु रावणात्मजः विचारयन् स्वम् च बलम् महाबलो युगक्षये सूर्य इवाभिवर्धत स जातमन्युः प्रसमीक्ष्य विक्रमम् स्थितस्थिरः संयति दुर्निवारणम् समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शितैः शरैस्त्रिभिः ततः कपिम् तम् प्रसमीक्ष्य गर्वितम् जितश्रमम् शत्रुपराजयोचितम् अवैक्षताक्षः समुदीर्णमानसम् सबाणपाणिः प्रगृहीतकार्मुकः स हेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिम् तयोर्बभूव प्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् ववौणवायुः प्रचचाल चाचलः कपेः कुमारस्य च वीर्यसंयुगम् ननाद च द्यौरुदधिश्च चुक्षुभे स तस्य वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविशानिवोरगान् समाधिसंयोगविमोक्षतत्त्वविच्छरानथ त्रीन् कपिमूर्ध्न्यताडयत् स तैः शरैर्मूर्ध्नि समम् निपातितैः क्षरन्न सृद्दिग्धविवृत्तनेत्रः नवोदितादित्यनिभः शरांशुमान् व्यराजतादित्य इवांशुमालिकः ततः प्लवङ्गाधिपमन्त्रिसत्तमः समीक्ष्यतम् राजवरात्मजम् रणे उदग्रचित्रायुधचित्रकार्मुकम् जहर्ष चापूर्यत चाहवोन्मुखः समन्दराग्रस्थ इवांशुमाली विवृद्धकोपो बलवीर्यसंवृतः कुमारमक्षम् सबलम् सवाहनम् ददाहनेत्राग्निमरीचिभिस्तदा ततः स बाणासनशक्रकार्मुकः शरप्रवर्षो युधि राक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले बलाहको वृष्टिमिवाचलोत्तमे कपिस्ततस्तम् रणचण्डविक्रमम् प्रवृद्धतेजो बलवीर्यसायकम् कुमारमक्षम् प्रसमीक्ष्य संयुगेन नादहर्षाद्घनतुल्यनिस्वनः स बालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युः क्षतजोपमेक्षणः समाससादा प्रतिमम् रणे कपिम् गजो महाकूपमिवावृतम् तृणैः स तेन बाणैः प्रसभम् निपातितैश्चकारनादम् घननादनिस्वनः समुत्सहेनाशुनभः समारुजन् भुजोरुविक्षेपणघोरदर्शनः तमुत्पतन्तम् समभिद्रवद्बली स राक्षसानाम् प्रवरः प्रतापवान्
रथीरथः श्रेष्ठतरः किरञ्छरैः पयोधरः शैलमिवाश्मवृष्टिभिः सताञ्छरांस्तस्य हरिर्विमोक्षयंश्चचार वीरः पथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन्मनोजवः संयति भीमविक्रमः तमात्तबाणासनबाहवोन्मुखम् क्रमास्तृणन्तम् विविधैः शरोत्तमैः अवैक्षताक्षम् बहुमानचक्षुषा जगामचिन्ताम् स च मारुतात्मजः ततः शरैर्भिन्नभुजान्तरः कपिः कुमारवर्येण महात्मना नदन् महाभुजः कर्म विशेषतत्त्वविद्विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययम् कर्म महन्महाबलः न चास्य सर्वाहवकर्मशालिनः प्रमापणे मे मतिरत्र जायते अयम् महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयम् कर्म गुणोदयादयम् सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते माम् प्रमुखोऽग्रतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रकारिणः न खल्वयम् नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणम् ह्यस्य ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुम् क्षमः इति प्रवेगम् तु परस्य तर्कयन् स्वकर्मयोगम् च विधाय वीर्यवान् चकार वेगम् तु महाबलस्तदा मतिम् च चक्रेऽस्य वधे तदानीम् स तस्य तानष्टवरान् महाहयान् समाहितान् भारसहान् विवर्तने जघानवीरः पथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः स तस्य पिङ्गाधिपमन्त्रिनिर्जितः स भग्ननीडः परिवृत्तकोबरः पपात भूमौ हतवाजिरम्बरात् सतम् परित्यज्य महारथो रथम् सकार्मुकः खड्गधरः खमुत्पतन् ततोऽभियोगादृशिरुग्रवीर्यवान् विहाय देहम् मरुतामिवालयम् कपिस्ततस्तम् विचरन्तमम्बरे पतत्रिराजानिलसिद्धसेविते समेत्यतम् मारुतवेगविक्रमः क्रमेण जग्राह च पादयोर्दृढम् सतम् समाविध्य सहस्रशः कपिर्महोरगम् गृह्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः स भग्नबाहूरुकटीपयोधरः क्षरन्न सृङ्निर्मथितास्थिलोचनः सम्भिन्नसन्धिः प्रविकीर्णबन्धनो हतः क्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतम् चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैः समागतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैर्हते कुमारे स कपिर्निरीक्षितः निहत्यतम् वज्रिसुतोपमम् रणे कुमारमक्षम् शतजोपमेक्षणम् तदेव वीरोऽभिजगामतोरणम् कृतक्षणः काल इव प्रजाक्षये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 47 सर्गः।